षड्भ्यः परयोरिति बहुवचननिर्देशः अर्थप्राधान्यसूचनार्थः षडर्थगतसंख्याभिधायिनोः इति फलितोऽर्थः। इदानीं षड्भ्यो लुक् इति सूत्रम्। षड्भ्यपरयोः जश्शसोः लुक् भवति। षट्संज्ञा परतः या जस् विभक्ति या च शस् विभक्ति तयोः लुक् अनेन विधीयते। अतः षड्भ्यः अस्ति पञ्चम्यन्तमतः परयोः इति आगच्छति। षड्भ्य अतः कौमुद्यामर्थः षड्भ्यः परयोः इति उक्तं। जश्शसोः लुक् स्यात् इति उक्तम्। इदानीं शङ्का अत्र षड्भ्यः इति बहुवचनान्तप्रयोगः सूत्रे किमर्थः? शशः इति स्यात्। शस् शब्दः अस्ति तस्य प्रथमा या शशः इति। इदानीं भवन्तः वक्तुं शक्नुवन्ति यत् नित्यबहुवचनान्तः अयं शब्दः कथम् इति। शब्दस्वरूपस्य अनुकरणं कृत्वा कर्तुं शक्यते, चिन्ता नास्ति। अनुकरणं कृत्वा शब्दस्वरूपस्य अनुकरणं कृत्वा शशः इति प्रयोगो भवति अनुकरणेन। एवं संख्यात्वेन अत्र अस्मिन् सूत्रे संख्यात्वेन नास्ति इति कृत्वा बहुवचनमपि न भवति। किञ्च अत्र शब्दस्वरूपस्य अनुकरणं कृत्वा अपि तथा कर्तुं शक्यते। एवं च षड्भ्यः इति बहुवचनान्तनिर्देशः तदग्रे आगच्छति। अर्थस्य प्राधान्यम् अत्र गौणे न भवेत् इति। एवं च षड्भ्यः इति बहुवचनान्तनिर्देशः किमर्थम् इति चेत् तस्य समाधानं सा वदति अर्थप्राधान्यसूचनार्थः। बहुवचननिर्देशस्य प्रयोजनं सा वदति अर्थात् षड्गतसंख्यायाः प्राधान्यं यत्र भवति, प्राधान्यं यत्र भवति तत्रैव जश्शसोः लुक् स्यात्। यत्र प्राधान्यं न भवति तत्र लुक् न भवेत्। अतः एतदर्थम् अत्र बहुवचननिर्देशः कृतः इति। बहुवचननिर्देशो अर्थप्राधान्यसूचनार्थः। यतोहि इदानीं षडर्थगतसंख्या तु प्रकृत्या एव बुध्यते। षडर्थगतसंख्या कुत्र बुध्यते? प्रकृत्या एव खलु बुध्यते। तर्हि जस् शस् इत्यनेन तर्हि किं प्रतिपाद्यते? तयोः कः अर्थः स्यात्? तयोः अर्थः कः स्यात्? षडर्थगतसंख्यात्वं कुत्र अस्ति? प्रकृतौ एव अस्ति। तर्हि जश्शस्भ्यां किं क्रियते? तदेव षडर्थगतसंख्याभिधायिनोः। अथ षडर्थगताया संख्या प्रकृतो विद्यमानं यत् संख्यावाचकत्वं तत् अभिधायकत्वेन जश्शसोः उपस्थितिः। संख्यात्वं तत्रैव अस्ति परन्तु तस्य अभिधायकम् अतः खलु प्रत्ययानां द्योतकत्वम् इति उक्तं। षडर्थगतसंख्या प्रकृतावेव अस्ति परन्तु तस्य अभिधायकत्वेन उपस्थितस्य जशः शशः अनेन लुक् विधीयते। एवं च यत्र षडर्थगतसंख्यायाः प्राधान्यं भवति अर्थात् संख्यायाः गौणत्वं यत्र नास्ति तत्रैव जश्शसोः लुक् भवति इति अर्थः बहुवचननिर्देशेन ज्ञायते। बहुवचननिर्देशो अर्थप्राधान्यसूचनार्थ षडर्थगतसंख्याविधायिनो इति फलितोऽर्थः। अतः अयमर्थः षडर्थगतसंख्या प्रकृतौ एव स्थिते जश्शसो किं क्रियते इत्युक्ते तस्याः संख्यायाः अभिधायको इमो। एवं च तयोः संख्यायाः अभिधायको यौ जश्शसौ तयोः लुक् अनेन विधीयते। तयोः लुक् अनेन विधीयते। शब्दरत्नः बहुवचने इति अन्यथा शशः इत्येव वदेत्। कुत्र अस्ति?
हाँ तदेव बहुवचन निर्देशः किमर्थः इति अन्यथा किं स्यात् शशः इत्येव वक्तुम् उचितं स्यात् लाघवं स्यात् परन्तु यत् अर्थप्राधान्यसूचनार्थम् अत्र बहुवचनस्य निर्धेय अर्थः संख्यायाः यत्र प्राधान्यमस्ति षडर्थगतसंख्यायाः प्राधान्यं यत्र अस्ति तत्रैव जस्यशोः लुक् यथा स्यात् तदर्थमत्र बहुवचननिर्देशः बहुवचनमिति अन्यथा श्वशः इत्येव वदेत् समासादिषु गौणत्वं भवति खलु संख्यायाः प्राधान्यं तदानीं न भवति खलु समासादिस्थले संख्यायाः बहुव्रीहि इत्यादिषु स्थलेषु तदानीं तस्य संख्यायाः प्राधान्यं न अन्यपदार्थस्य प्राधान्यं भवति खलु एवं तत्र तु प्राधान्यं न भवति खलु संख्यायाः प्राधान्यं न भवति खलु तदानीं तत्र जस्यशोः लुक् कर्तुं न समर्थः अर्थप्राधान्येति षट्शब्देन षट्संज्ञकः शब्दस्तदर्थसंख्याश्रयश्च इत्युभयमपि विवक्षितं तेषां बहुत्वादिदं बहुवचनम् शब्दरत्नकारः इतोपि किञ्चित् स्पष्टीकरोति अर्थगतप्राधान्यं नाम षट्शब्देन षट्संज्ञकः यः शब्दः तदर्थस्यापि शब्दस्यापि तदर्थस्यापि उभयोः यत्र प्राधान्यं केवलम् अर्थस्य प्राधान्यं वदामश्चेत् न भवति अतः शब्दार्थयोः उभयोः शब्दोऽपि तत्र उपस्थितः स्यात् अर्थस्यापि प्राधान्यं यत्र स्यात् तत्र जस्यशोः लुक् भवति इति वक्तुं शक्यते षट्शब्देन षट्संज्ञकः शब्दः तदर्थसंख्याश्च संख्याश्रयश्च इत्युभयमपि विवक्षितम् तेषां बहुत्वात् इति बहुवचनम् तेषां बहुत्वात् केषां तेषां बहुत्वात् बहुत्वमस्ति तत्र अतः बहुवचनम् अग्रे तत्र अर्थात् परत्वं स्वगत संख्या अनुवादकत्वरूपं गौणम् तदर्थात् परत्वं स्वगत संख्यानुवादकत्वरूपं गौणम् तदर्थात् संख्यागत अर्थः कुत्र अस्ति इदानीं प्रकृतौ तस्य अनुवादकत्वेन उपस्थितौ को संख्यात्वम् अत्रैव अस्ति प्रकृतौ एव अस्ति तस्य अनुवादको को तादृशयोः जस्यशोः अत्र लुक् विधीयते तदर्थात् परत्वं स्वगत संख्यानुवाद स्वगत मन प्रकृतिगत यत् संख्यात्वं तस्य अनुवादकत्वेन उपस्थितौ यौ जस्यशौ तयोः लुक् भवति किम् तदाह षडर्थेति तेन गौणेन इदं प्राचामनुरोधेन षड्भ्यः इति बहुवचनं तिसृभ्य इतिवत् षट्संज्ञकानां बहुत्वाञ्च न हि सर्वत्र जातिनिर्देश एवोचितः आचार्यशैली वा षट्शब्दस्य इदानीं तदाह षडर्थेति मूले मनोरमायाम् उक्तं किमुक्तं षडर्थगतसंख्याविधायिनोः इति अर्थात् संख्यायाः अभिधायिनौ यौ कौ जस्यशौ तेन गौणेन अर्थात् षडर्थगतसंख्या कुत्र स्यात् प्रकृतौ स्यात् तस्य अनुवादको अभिधायकौ द्वौ तयोः लुक् भवति एवं च संख्यायाः प्राधान्यं नास्ति अथा गौणत्वमस्ति तत्र इदं सूत्रं जस्यशोः लुक् न करोति इति अर्थः आगतः वाचकौ तदाह षडर्थेति तेन गौणेन एवं च यत्र संख्यायाः प्राधान्यं षडर्थगतसंख्यायाः प्राधान्यं तादृशस्थले जस्यशोः लुक् विदधाति इदं सूत्रम् इदं प्राचामनुरोधेन बहुत्वनिर्देशस्य चारितार्थ्यं प्रतिपादयितुं कामाः इत्थं ब्रुवन्ति किं ब्रुवन्ति यत्र संख्यायाः प्राधान्यं बहुत्वस्य प्रयोजनं वदन्ति बहुत्वं किमर्थं प्रयुक्तम् इत्युक्ते संख्यायाः प्राधान्यं द्योतयितुं बहुत्वं प्रयुक्तम् इति
प्राचीनाः इत्थं ब्रुवन्ति वस्तुना इदं प्राचा अनुरोधेन षड्भ्यः इति बहुवचनं पठते षड्भ्यः इति बहुवचनं तिसृभ्यः इति वत् तिसृभ्यो जस् इति सूत्रे यथा तिसृभ्यः इति बहुवचननिर्देशः कृतः अर्थात् षडर्थगतसंख्या प्रकृतौ प्रधानत्वेन आरोप्य यथा बहुवचनं कृतं तत्र अत्रापि षड्भ्यः इत्यत्रापि बहुत्वगत अर्थम् आरोप्य अत्रापि बहुत्वनिर्देशः कृतः यथा तिसृभ्यो जस् इत्यत्र बहुत्वगत अर्थम् आरोप्य कुत्र आरोप्य प्रकृतौ आरोप्य षड्भ्यः इति तिसृभ्यः इति उक्तं तथैव अत्रापि अन्यदपि कारणं वदति न केवलम् एतदर्थमेव अत्र बहुत्वनिर्देशः अपि तु अन्यदपि कारणम् अस्ति किमिति तिसृभ्यो जस् तिसृभ्यो जस् वैदिकं किम् अस्ति एकवारं पश्यन्तु स्यात् तिसृभ्यो जस् अस्ति जसः किं विदधाति तदेव वैदिकप्रक्रियायाम् अस्ति तिसृभ्यः जसः उदात्तस्वरः विद्यते एवं वा तदेव जसः अन्तोदात्तस्वरः एवं च तत्र बहुत्वनिर्देशः कथं कृतः इत्युक्ते तद्गतबहुत्वं प्रकृतौ आरोप्य तत्र बहुत्वनिर्देशः कृतः तथा यहापि षड्भ्यः इत्यत्रापि षड्गतबहुत्वम् आरोप्य अत्र बहुवचनं कृतम् पूर्वं किम् उक्तं यत्र संख्यायाः प्राधान्यम् इति उक्तम् इदानीम् अयं किं वदति बहुत्वस्य आरोपः प्रकृतौ कृत्वा अत्र बहुत्वम् अस्ति खलु त्रित्वे यथा बहुत्वम् अस्ति तथा शशि अपि बहुत्वम् अनुकरणम् अपि बहुत्वं खलु अतः तत् बहुत्वं प्रकृतौ आरोप्य तथा बहुवचननिर्देशः कृतः षड्भ्यः इति बहुवचनं तिसृभ्यः इति वत् षट्संज्ञकानां बहुत्वाच्च किञ्च षट्संज्ञकाः केषां षट्संज्ञा भवति श्नान्ता षट् श्नान्ता षट् इत्युक्ते शान्तनान्तसंख्या बहुत्ववाचकाः एव भवन्ति इति कृत्वा अतः अपि बहुवचनं प्राचां बहुत्वस्य पृथक् प्रयोजनमासीत् प्राचाम् अनुरोधेन बहुत्वस्य प्रयोजनं पृथक् आसीत् इदानीम् अयम् अन्यथा वदति किं वदति बहुत्वसंख्या प्रकृतौ आरोप्य बहुत्वनिर्देशः अथवा शान्तनान्तसंख्या तु बहुत्वे भवन्ति इति कृत्वा बहुत्वनिर्देशः एवं तर्हि किं भवति बहुत्वं भवति अतः तथा बहुत्वम् आरोप्य तत्र बहुत्वनिर्देशः षट्संज्ञकानां बहुत्वाच्च न हि सर्वत्र जातिनिर्देशः एव उचितः बहुत्व उद्दिश्य बहुवचनं किमर्थं जातिनिर्देशः तु कर्तुं शक्यते खलु एकवचनेनापि जातिनिर्देशः क्रियते खलु यथा बहवः छात्राः आगच्छन्ति छात्रः आगच्छति इत्यपि प्रयोगः भवति खलु तत्र जातित्वविवक्षायां छात्रसमुदायः छात्रजातिः आगच्छति इति एवं च जातित्वविवक्षायामपि प्रथमः प्रयोगः दृश्यते खलु प्रथमान्तप्रयोगः दृश्यते एकवचनप्रयोगः दृश्यते एव एवं च अत्रापि जातित्वविवक्षायां यद्यपि बहुत्वसंख्या इष्यते तथापि भवतु जातित्वनिर्देशात् शशः लुक् इत्येव भवतु इति चेत् आचार्याणां सा शैली नास्ति सर्वत्र बहुत्वविवक्षां कर्तुं जातिविवक्षया तथा बहुत्वं न निर्दिशति सा शैली आचार्यस्य नास्ति अन्यथा अग्रे वदति न हि सर्वत्र जातिनिर्देशः एव उचितः अत्र टीकायां किमपि उदाहरणं ददाति उदात्तानुदात्तस्य इति उदात्तानुदात्तस्य इति सूत्रेण उदात्तपरस्य अनुदात्तस्य स्वरितस्वरः विधीयते उदात्तपरस्य अनुदात्तस्य स्वरितस्वरः
इदानीम् अनुदात्तस्य इति प्रथमादेशात् सर्वस्यापि अनुदात्तस्य स्वरितसरः इति वक्तुं न शक्यते। तत्र जातिनिर्देशः अस्ति, अतः सर्वस्यापि अनुदात्तस्य स्वरितस्वरः भवति इति वक्तुं न शक्यते। अतः प्रथमान्तं प्रयोगं कृत्वा जातित्वात् बहुत्वविवक्षा इति वक्तुं सर्वत्र न शक्यते। अतः अत्र जातित्वविवक्षायां प्रथमान्तप्रयोगः न कृतः। किञ्च आचार्यशैली अपि तथा नास्ति। आचार्यशैली अपि तथा नास्ति। यदि जातित्वविवक्षायां प्रथमान्त एव प्रयोगः स्यात् तर्हि सर्वादीनि सर्वनामानि तत्र बहुत्वप्रयोगः किमर्थं कृतः आचार्येण? तत्रापि एकत्वं प्रयुज्य सर्वेषां सर्वादि गणपठितानां सर्वेषामपि ग्रहणं कर्तुं शक्नुयात्, परन्तु सर्वादीनि इति बहुत्वेन तेन प्रयुक्तम्। तत्रापि जातिनिर्देशपुरस्सरम् एकवचनान्तेनैव प्रयोगः कर्तुं शक्यते स्म खलु, परन्तु तथा आचार्येण न कृतम्। अतः आचार्यस्य शैली अपि नास्ति यत् एकत्वम् उक्त्वा जातित्वात् बहुत्वस्य अर्थः प्रतिपादनं, तथा आचार्यस्य शैली अपि नास्ति। अतः तथा वक्तुं न शक्यते। षट्शब्दस्य बहुवचनान्तस्यैव संज्ञात्वाच्च। किञ्च संज्ञा कस्य भवति? बहुत्व अभिधायकस्य षट्शब्दस्यैव खलु, अतः बहुवचनेन निर्देशः। कारणत्रयं प्रदर्शितं। किं सर्वत्र जातिनिर्देशं कर्तुं न शक्यते, सा आचार्यशैली अपि नास्ति, किञ्च संज्ञा कस्य भवति? बहुत्वसंख्यायाः भवति खलु, अतः बहुत्वनिर्देशः अत्र कृतः। तस्मात् इदं विहितविशेषणं परं पञ्चादीनामपि एवं च बहुत्वनिर्देशात् ततः परं पञ्चमीनिर्देशः कृतः। पञ्चमीनिर्देशः कृतः इति कृत्वा अत्र कथम् अर्थः कल्प्यते? कथम् अर्थः कल्प्यते? षड्भ्य विहितयोः जश्शोः, षड्भ्यः विहितयोः जश्शोः लुक् भवति इति विहितविशेषणम् अत्र स्वीकृतम्। तस्मादिदं विहितविशेषणं परमपञ्चादीनामपि संख्याप्रकारकसंख्येय पठति वा? संख्याप्रकारक संख्येय विशेष्य बोधजनकत्वेन संख्यावाचितया षट्त्वम् अस्ति एव। षट्त्वम् अस्ति एव। ननु इदानीं यदि विहितविशेषणम् इति अङ्गीक्रियते, षट्भ्यः विहितयोः जश्शोः लुक् भवति इति विहितविशेषणम् अङ्गीक्रियते, तदानीं परमपञ्च इत्यादिषु जश्शोः लुक् न स्यात्। यतोहि पञ्चशब्दात् न अत्र जस् विहितः, न वा शस् विहितः। परमपञ्च इति शब्दात् खलु जस् शस् विहितः। तर्हि इदानीं जश्शोः लुक् न भवति खलु, जश्शोः लुक् न भवति खलु इति चेत् परमपञ्चादीनामपि संख्याप्रकारकसंख्येयविशेष्यकबोधजनकत्वम् अस्ति। यथा पंच षट् इत्यादिषु कथं शब्दबोधो भवति? संख्याप्रकारकसंख्येयविशेष्य, अतः तस्य विशेष्यत्वं तस्य संख्येयस्य। संख्यायां संख्यावाचकत्वं संख्येयवाचकत्वम् उभयं भवति इति जानन्ति खलु। एवञ्च विंशत्याद्याः सदा इति वदति वा? तथापि संख्येयवाचकत्वम् अस्ति खलु। संख्येयवाचकत्वम् अस्ति चेत् संख्याविशेषणत्वेन तु भवत्येव। संख्येयवाचकत्वमेव आदशान्तशब्दानां संख्येयवाचकत्वमेव, परन्तु संख्येय कुत्र तिष्ठति? तस्य अधिकरणं किम्? आधारः संख्यायां खलु संख्येयत्वं स्यात्। अतः संख्याविशेष्यत्वेन तस्य उपस्थितिस्तु भवत्येव। एवञ्च परमपञ्च इत्यादिषु अपि संख्याविशेष्यक संख्येय संख्याप्रकारक संख्येयविशेष्यत्वम् अस्ति एव। संख्यायाः प्रकारत्वं संख्येयस्य विशेष्यत्वं परमपञ्च इत्यादिषु अपि अस्ति इति कृत्वा, इत्युक्ते पञ्चशब्दस्य प्राधान्यं तत्रापि अस्ति एव। अस्ति वा न वा? अस्ति इति कृत्वा तत्रापि जश्शोः लुक् भवति, तत्र क्लेशः नास्ति। किमिति?
हाँ भवति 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 अतः खलु तयोः विहितविशेषणस्य लुक् भवति इति वक्तुं शक्यते षट्संज्ञा भवति इत्यतः एव जश्चोः लुक् भवति इति वक्तुं शक्यते हा इदानीं षड् पुरुषाः सन्ति हा तत्रापि संख्याविशेषेण वर्तते इति उच्यते। किमिति हा संख्येयविशेष्यत्वम् अस्ति संख्येयविशेष्यत्वं कुत्र तिष्ठति संख्येयस्य विशेष्यत्वं संख्या संख्येय किं निरूपितं विशेष्यत्वं तत्र अस्ति षट् इति संख्येयवाचके किं निरूपितविशेष्यत्वं तत्र अस्ति हाँ केन निरूप्यते तस्य विशेष्यत्वं केन निरूप्यते कश्चन संख्यासंख्ययोः विशेषविशेषभावः नावगतः दशसंख्यापर्यन्तं संख्येयवाचकत्वम् इति अस्ति हाँ तदेव आदशान्त तदेव एवञ्च संख्येयवाचकत्वं संख्येयवाचकत्वम् एतेषामस्ति संख्येयस्य विशेष्यत्वम् अङ्गीकर्तव्यं तत्र प्राधान्यं खलु तर्हि संख्येयस्य विशेष्यत्वं किं निरूपितमस्ति विशेष्यत्वं किमपि निरूपितत्वं स्यात् खलु केनचित् निरूपितं स्यात् खलु तत् अरे संख्येय कुत्रचित् तिष्ठेत् खलु संख्येयं कुत्रचित् तिष्ठेत् खलु उदाहरणं तदेव भवान् यद् वदति तदेव उदाहरणं प्रकारता निरूपितविशेष्यत्वं वक्तव्यं किं निरूपितविशेष्यत्वं तत्र प्रकारता नाम विशेषणता विशेष्यत्वं किञ्चित् विशेषणता निरूपित विशेष्यत्वं वक्तव्यं खलु अतः संख्येयवाचकत्वे संख्येयवाचकत्वस्य यदा विशेष्यत्वम् अङ्गीक्रियते तदानीं किं निरूपितविशेष्यत्वम् अस्ति केनचित् निरूपित विशेष्यत्वं संख्या संख्या निरूपित संख्येय विशेष्यत्वं संख्याप्रकारक संख्येय विशेष्यत्वं खलु अवगतम् इदानीं हाँ परमपञ्च इत्यत्रापि संख्यानिरूपित संख्येयवाचकत्वं तस्य अस्ति इत्यतः तस्मात् विहितयोः जश्चोः लुक् भवति इति वक्तुं शक्यते तत्रापि पुरुषाः इत्यत्रापि इदानीं पञ्चनिरूपितविशेषत्वं वर्तते कुत्र पुरुषे हाँ तर्हि तेषामपि षट्संज्ञा स्यात् कुत्र केषां पुरुषाः तेषां शान्तत्वं नान्तत्वं संख्यावाचकत्वं नास्ति खलु षट्संज्ञा कथं भवति षट्संज्ञा केषां भवति केवलं विशेषता निरूपणेनैव षट्संख्या भवति वा षट्संज्ञा भवति वा संख्यावाचकस्य अस्ति वा सः संख्यावाचकत्वम् अस्ति वा तस्य नान्तत्वम् अस्ति संख्येयविशेष्यत्वं संख्याप्रकारक संख्येयविशेष्यत्वं तादृश नकारं संख्यावाचकं पदं वा तत् हाँ भवतु यथा प्रियपञ्च इत्यादौ अधिदेशः क्रियते कः अतिदेशः क्रियते संख्याविशेषत्वं वर्तते इत्यतः संख्यावाचकत्वं वर्तते इति उच्यते एवं पञ्चराजानः इति राजानः इत्युक्ते पञ्च इति आशयेन मया उक्तं राजानः तत्रापि पञ्चविशेषत्वं वर्तते संख्याविशेषत्वं वर्तते इति मत्वा विशेष्यत्वम् अस्ति परन्तु षट्संज्ञा कथं भवितुमर्हति प्रियपञ्च इत्यत्र यथा तत्र पञ्चनिति अस्ति शब्दः नान्तशब्दः संख्यावाचकत्वेन अस्ति
राजन् शब्द संख्यावाचकत्वेन नास्ति खलु। तर्हि इदानीं प्रियपञ्चनित्यस्यापि भवति तर्हि प्रियाः पञ्च इत्यस्य बहुव्रीहि भवति। अन्यथा भवान् चिन्तयति, अन्यथा भ्रमति। नान्तत्वं यद्यपि तत्र अस्ति, परन्तु संख्यावाचकत्वं राजन् शब्दस्य अस्ति वा? षट्संज्ञा कस्य भवति? शान्त नान्त संख्यावाचकस्य खलु। राजन् शब्दस्य नान्तत्वेपि संख्यावाचकत्वम् अस्ति वा तस्य? कथं विवक्षा? एवं सर्वत्र सर्वे सर्वपदादेशः इति योगिनां दृष्ट्या वो अस्मदादीनां दृष्ट्या न भवति। विवक्षा कथं कर्तुं शक्यते? तथा कर्तुं न शक्यते। अस्तु, चिन्तयतु कदाचित्। परमपञ्चादीनां संख्याप्रकारक संख्येयविशेषक बोधजनकत्वेन अथ परमपञ्च इत्यादिषु अपि तत्रापि पञ्च इत्यस्य विशेष्यत्वेन उपस्थितिः। पंच इत्यस्मिन् पदे वास्ति वा परम पंच इत्यस्मिन् समुदाय। अरे तत्र पञ्चशब्दस्य प्राधान्यमेव अस्ति, गौणत्वं नास्ति, प्राधान्यमेव। परमपञ्च इत्युक्ते तत्र पञ्चशब्दस्य प्राधान्यम् अस्ति इति कृत्वा जश्चोः लुक् भवति इति उच्यते। पञ्चशब्दस्य प्राधान्यं न समासेन पञ्चपदस्य तस्य प्राधान्यं तेन न अपगतं, तथैव तिष्ठति। कथं? किमर्थं नास्ति? एवं विहितविशेषणस्वीकारे अत्र न स्यात् इत्युक्ते अत्रापि तस्य विशेष्यत्वं न जहाति इति कृत्वा इतः अपि जश्चोः लुक् भवति इति उच्यते। परमपञ्चादीनामपि संख्याप्रकारक संख्येयविशेष्यक बोधजनकत्वेन संख्यावाचितया षट्त्वम् अस्ति एव। लोके गणनायां प्रसिद्धानामेव ग्रहणमित्यत्र न मानम्। लोके ये प्रसिद्धाः शब्दाः गणनायां ये प्रसिद्धाः शब्दाः तेषामेव संख्यावाचकत्वम् इत्यत्र तु न मानम्। परमपञ्च इत्यस्य लोके गणनायां प्रयोगः नास्ति खलु इति तु वक्तुं न शक्यते। तत्र संख्येयविशेष्यत्वं तु अस्ति इति कृत्वा तत्परस्य तत्परयोः जश्चोः लुक् भवति। एवं स्वीक्रियते, तथापि समासे कृते कदाचित् तद् गणनावाचकत्वेन नाङ्गीक्रियते खलु इति। परमपञ्च आगच्छन्ति, परमपञ्च आगच्छन्ति इत्युक्ते गणनायां तु स शब्दः न प्रयुक्तः, गणनायां प्रयुक्तः स शब्दः। अतः लोके प्रसिद्धिः कस्य अस्ति? यया गण्यते सा संख्या इति। अनया परमपञ्च पञ्चशब्देन गण्यते, परमपञ्च समुदायेन न गण्यते। तस्मात् इयं संख्या न स्यात् इति कदाचित् भ्रान्तिः स्यात्, सा भ्रान्तिः मास्तु। अत्र गणनायां नास्ति चेदपि पञ्चशब्दस्य तु संख्येयत्वेन विशेष्यत्वम् अस्ति इति कृत्वा तत्परस्य जश्चः लुक् भवति। जश्चः लुक् प्रसंगे एवं गणनायां ये सन्ति तेषामेव संख्यावाचकत्वम् इति तु तथा आग्रहः नास्ति। लोके गणनायां प्रसिद्धानामेव ग्रहणमित्यत्र न मानम्। उपसर्जने तु अतिक्रान्ताद्यर्थ प्राधान्यं न तु संख्याया इति न दोषः। यत्र अतिक्रान्तादि अर्थः आगच्छति, पञ्च अतिक्रान्तः कश्चित्, तत्र तु पञ्चशब्दः गौणः भवति, तदानीं ततः परस्य जश्चोः लुक् भवति इति वक्तुं न शक्यते। ततः वक्तुं न शक्यते। अत्र तु उपसर्जन परमपञ्च इत्यत्र पञ्चशब्दस्य उपसर्जनत्वं नास्ति। लोके गणनायां प्रसिद्धानामेव ग्रहणमित्यत्र न मानम्। उपसर्जने तु अतिक्रान्ताद्यर्थ प्राधान्यं न तु संख्यायाः इति न दोषः। स्पष्टं चैदं सर्वादिनिति सूत्रे भाष्ये तत्त्वम्। एवञ्च विहितविशेषणाङ्गीकारेऽपि परमपञ्च इत्यादिषु जश्चोः लुक् भवति। किमर्थं भवति? तत्र संख्येयत्वेन संख्याप्रकारक संख्येयविशेष्यत्वेन उपस्थितिः अस्ति इति कृत्वा तत्र जश्चोः लुक् भवितुं
अर्हति। अस्तु। शाब्दबोधे हाँ पंचत्व प्रकार का उत्तर पदार्थ प्रधान पंचत्व निरूपित तदेव पंचत्व निरूपित परम पंच एवं संख्यायाः तत्र विशेषणत्वं संख्येयस्य विशेष्यत्वं अग्रे प्रत्ययलोपे प्रत्ययलक्षणं स्थानिवत् सूत्रेण सिद्धे नियमार्थमिदं प्रत्ययस्य असाधारणं यत्र रूपं प्रयोजकं तदेव कार्यं प्रत्ययलोपे सति भवति न तु प्रत्ययसाधारणमिति। प्रत्ययलोपे प्रत्ययलक्षणं प्रत्ययलोपे प्रत्ययलक्षणम् इदं सूत्रमारभ्य प्रत्ययलुप्तेपि तत्प्रयुक्तं कार्यं भवति इति। इदानीं स्थानिवदादेशो अनल्विधौ इत्यनेन किं विधीयते? आदेशः स्थानिवत् स्यात्। तर्हि प्रत्ययलोपः यदि आदेशः स्थानिकः स्यात् प्रत्ययः स्यात्। एवं च प्रत्ययलक्षणेन यत् कार्यं कर्तुं वाञ्छन्ति भवन्तः तत् प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन यत् कार्यं कर्तुं वाञ्छन्ति तत् कार्यं स्थानिवदादेशो अनल्विधौ इत्यनेनापि सिद्ध्यति खलु। प्रत्ययलुप्तेपि अर्थात आदेशे प्रत्यय कार्यम अर्थात स्थानिगत कार्यम भवति इति। अतः तेन सूत्रेण गतार्थे इदं सूत्रं पृथक्तया किमर्थम् इति जिज्ञासितम्। प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रम् अर्थवत् सूत्रेणैव गतार्थे पुनः इदं सूत्रं किमर्थम् इति सूत्रेण गतार्थे पुनः इदं सूत्रं किमर्थम् इति स्थानिवत् सूत्रेण इदानीं नियमं प्रकल्पयति। किमर्थं? तर्हि सूत्रं तु आरब्धं तेनैव सूत्रेण गतार्थे पुनः इदं सूत्रम् आरब्धं व्यर्थं सत् ज्ञापयति किञ्चित् किञ्चित् नियमयति। किं नियमयति इति पश्यामः। स्थानिवत् सूत्रेण सिद्धे नियमार्थमिदं प्रत्ययस्य असाधारणं यत्र रूपं प्रयोजकं तदेव कार्यं प्रत्ययलोपे सति भवति न तु प्रत्ययसाधारणम् इति। इदानीं तर्हि स्थानिवत् सूत्रेणैव गतार्थे पुनः इदं सूत्रम् आरब्धम्। इदं सूत्रं किञ्चित् नियमयति। किं नियमयति? यत्र प्रत्ययस्य असाधारणं रूपं तत् कार्यप्रयोजकं भवति तत्र प्रत्ययलक्षणमेव भवति। तत्र प्रत्ययलक्षणं भवति। उदाहरणम् आगच्छति। मूले एव उदाहरणं ददाति सः। किञ्चित् नियमस्वरूपम् अवगच्छामः तदनन्तरं तस्य समन्वयः उदाहरणेन। यत्र प्रत्ययस्य असाधारणं स्वरूपम् अर्थात् सधर्मः प्रत्यये एव स्यात् अन्यत्र न स्यात् तादृशः धर्मः यत्र भवति तत्र प्रत्ययलक्षणं भवति। प्रत्ययस्य यः असाधारणः धर्मः यः धर्मः केवलं प्रत्यये एव स्यात् प्रत्यय उभयत्र न स्यात् तादृश स्थले प्रत्ययलक्षणस्य आवश्यकता विद्यते इति कृत्वा तत्र इदं सूत्रम् आवश्यकम्। इदं सूत्रं नियमयति यत् प्रत्ययस्य असाधारणरूपं यत्र प्रयोजकं कार्यस्य प्रयोजकं भवति तत्र अनेन सूत्रेण प्रत्ययलक्षणं क्रियते। तदेव कार्यं प्रत्ययलोपे सति भवति न तु प्रत्ययाप्रत्ययसाधारणं। यत्र प्रत्ययाप्रत्ययसाधारणं कार्यं तत्र अनेन सूत्रेण प्रत्ययलोपो न क्रियते। उदाहरणं वदति। कोऽपि पठति। तेन शोभनादृशदोषस्य सुदृष्टप्राशाद इत्यत्रास्तु सन्तस्य इति दीर्घो न। तेन शोभनादृशदो अस्य शोभनादृशदः अस्य अस्य प्रासादस्य दृशद् नाम पत्थर शिलाखण्डः। अस्मिन् भवने सम्यक् शिलाखण्डः
है तो बहुत अच्छा बना है ये भवन है सुदृशत प्रासादः हाँ एवं च शोभनाः दृशदः अस्य इत्यर्थे शोभना सुदृशत् प्रासादः इदानीं सुदृशत् प्रासादः इत्यत्र सुदृशत् इत्यत्र इतः परं जस् विभक्ति आगतः तस्य समासत्वेन लोपः सञ्जातः सुपोधातु प्रातिपदिकयोः लोपः सञ्जातः इदानीं लुप्ते जसः लोपे कृते इदानीं स्थानिवद्भावेन जस्त्वम् आगच्छति स्थानिवद्भावेन जस्त्वं यदा आगच्छति तदानीं प्रत्ययलक्षणम् आश्रित्य अस्य असन्तत्वं विवक्तुं शक्यते सुदृश जस् इत्यत्र अस्यैव तिष्ठति खलु एवं च कथमस्ति सुदृशदस् कथं भवति प्रत्ययलक्षणेन असन्तत्वम् आरोपयितुं यदि शक्येत तदानीं किं स्यात् सुदृशदस् स्थानिवद् आदेशेन जसः पुनः आनयन येन असन्तत्वं सम्पादनीयम् यस्य अन्ते अस्वोति सः असन्तः अग्रे अत्वसन्तस्य चालकत्व इति सूत्रम् आगच्छति तदर्थम् असन्तत्वं सम्पादनीयम् एवं च प्रत्ययलक्षणेन असन्तत्वं यदा सम्पाद्यते तदानीम् असन्तः अयं भवति असन्तो भवति चेत् अत्वसन्तस्य च धातु इत्यनेन दीर्घः भवेत् परन्तु न भवति किमर्थं न भवति यत् कार्यस्य प्रयोजकं किमस्ति असन्तत्वं न केवलं प्रत्ययनिष्ठधर्मः असन्तत्वं न केवलं प्रत्ययनिष्ठः प्रत्ययाप्रत्यय उभयत्रापि अस्माभिः पूर्वमपि दृष्टं कुत्र उदाहरणम् इतः पूर्वं हल्यां दीर्घादित्यत्र दृष्टं कुत्र अत्वसन्तस्य प्रसङ्गः उखास्रस् एवं च प्रकृतौ अपि असन्तत्वं दृश्यते एव एवं च असत्त्वं यत् किमिति सौपरे इति उक्तं वा समुदायः तु सौ अस्ति खलु समासे कृते समुदायः तु सौ अस्ति खलु अव्यवहितत्वं तु न विवक्षितं खलु समुदायः तु अस्ति एव खलु समुदायः तु सुत्वं तु अस्ति एव खलु सुदृश अलौकिक विग्रहवाक्ये जस् लुप्तः तस्य स्थानिवद्भावेन आनयनम् एवं च सुदृशदश् नास्ति वा नास्ति अस्ति असन्तत्वम् आगतं वा न वा एवं च असन्तत्वम् आश्रित्य अत्र कः विधीयते दीर्घः विधीयते कुत्र सु अस्ति खलु परे अस्ति खलु अग्रे सुपरकत्वं तु अस्ति एव अव्यवहितपरकत्वं पूर्वत्वं तु न विवक्षितं खलु एवं च तर्हि इदानीम् असन्तत्वम् अस्ति इति कृत्वा दीर्घः प्राप्तश्चेत् अतः यत्र प्रत्ययस्य असाधारणधर्मः भवति तत्रैव प्रत्ययलक्षणं भवति इति नियमः क्रियते तदानीम् असन्तत्वप्रयुक्तं यत् कार्यं किं कार्यं दीर्घरूपकं कार्यं तत् न प्रत्ययमात्रवर्गम् असन्तत्वं कदाचित् प्रकृतौ अपि भवति इति कृत्वा तादृशस्थले प्रत्ययलक्षणं न भवति अतः नियमः क्रियते यत्र प्रत्ययस्य असाधारणधर्मः कार्यस्य प्रयोजकं तत्तादृशस्थले एव प्रत्ययलक्षणं भवति अतः अत्र
असन्तत्वं न प्रत्ययस्य असाधारणधर्मः तत् प्रत्यय उभय साधारणधर्मः इति कृत्वा अत्र प्रत्ययलक्षणं न भवति तेन अत्र अत्वसन्तस्य च धातुः दीर्घः न भवति अतः स्थानिवत् सूत्रेणैव गतार्थे पुनः इदं सूत्रम् आरब्धम् इदं सूत्रं नियमयति किं नियमयति यत्र प्रत्ययस्य नियमस्य स्वरूपं मनसि स्थापयन्तु यत्र प्रत्ययस्य असाधारणं यत्र रूपं प्रयोजकं तदेव कार्यं प्रत्ययलोपे सति भवति न तु प्रत्ययाप्रत्ययसाधारणम् तेन शोभनादृशदो अस्य सुदृशत्प्रासाद इत्यत्र अत्वसन्तस्य इति दीर्घो न यद्वा यत्र प्रत्ययः प्राधान्येन श्रीयते तत्राल् विधित्वेऽपि विध्यर्थमिदम् तेन अग्रणे इत्यत्र हलादो प्रति शब्दरत्नं तत् पुनः भिन्नः विषयः इदानीं नियमार्थत्वं प्रतिपादितं नियमार्थत्वम् अहं किञ्चित् आदौ एव स्पष्टं करोमि भाष्यकाराणां मते इदं सूत्रं नियमार्थं भाष्यकाराणां मते अतः भाष्याशयं मनसि निधाय नियमार्थत्वमस्य प्रकटितम् अग्रे इदानीं यत् पठति सः तद् वार्तिककारमतम् अनुसृत्य अस्य विध्यर्थमपि प्रतिपादयति अस्य सूत्रस्य विध्यर्थमपि प्रतिपादयति तदग्रे आदौ किञ्चित् नियमार्थत्वविषये शब्दरत्नकारणं कः आशयति किञ्चित् पश्यामः कः पठति सिद्धे इति तृणः इति सूत्रे अचि न इत्यनुवृत्त्या तृणः इत्यादि व्यावृत्तौ हलि इत्यनुवृत्त्या अत्रिणेड् इत्यस्य सिद्धिः शास् इत् अङि अजादो ङति चेत् ङेवेति नियमेनाजादि व्यावृत्तौ तत्र हल् ग्रहणाकरणेन मित्रशीरित्यस्य सिद्धरेव मन्यत्रापीति भावः इदानीं किमुक्तं किमर्थम् अस्य नियमत्वपक्षः अङ्गीकृतः स्थानिवत् सूत्रेणैव सिद्धे इति उक्तं वस्तुतः स्थानिवत् सूत्रेणैव सिद्धे इति कथं वक्तुं शक्यते यतोहि स्थानिवत् सूत्रं कुत्र अनल्विधौ तु न प्रवर्तते खलु अल्विधौ तु न प्रवर्तते खलु अल्विधौ न प्रवर्तते अतः अल्विधौ इदं सूत्रं चरितार्थं खलु अल्विधौ इदं सूत्रं व्यर्थं स खलु नियमयति अल्विधौ इदं सूत्रं चरितार्थं यथा उदाहरणं वदति अत्रिणेट् अत्रिणेट् कुत्र रूपमिदं कुत्र रूपम् अत्रिणेट् तृः हिंसायाम् इति धातु तृः हिंसायाम् इति धातु तस्य लङि प्रथम पुरुष एकवचने अतृह त इदानीम् अयं धातुः रुधादिगणे वर्तते अतः श्नम् विकरणः अतः किं जायते तृणः न संपूर्णम् अतृणः त हल्ङ्यापि दीर्घासु तस्य प्रथम हल् इत्यनेन तकारस्य लोपः इदानीम् अतृणः इत्यवस्थायां तृणः इम् इत्यनेन इम् विधेयम् इम् कदा विधीयते तृणः इम् इति सूत्रस्य कः अर्थः एवं संकेतयति किंचित मोबाइल पश्यतु अष्टाध्यायी.com अर्थं वदतु इति एवं करोति हलादौ पिति परे इं स्यात् एवं च कृतश्नमः तृ धातोः कृतश्नमः हलादौ पिति परे इं स्यात् एवं च इदानीं तकारः लुप्तः प्रत्ययस्थयः तकारः हल्ङ्याभ्य इति सूत्रेण लुप्तः इदानीं हलादौ इति हलादौ कथनेन स्थानीयभावेन आनेतुं न शक्यते अल्विधि अस्ति तत्र खलु हल् इति अल्विधि खलु एवं च अल्विधौ तु तकारम् आनेतुं न शक्यते स्थानीयभावेन तकारम् आनेतुं न शक्यते इति कृत्वा तर्हि किं क्रियते अनेन प्रत्ययलक्षणेन प्रत्ययलक्षणम् आनीय
तृणः इम् इति इम् कुर्मः प्रत्यय लुप्तेपि तकारे लुप्तेपि तत्प्रयुक्तं कार्यं तदाश्रित्य कार्यं किमाश्रित्य कार्यं हलादोपिति निमित्तकं कार्यं किं रूपं कार्यं तृणः इम् विधाय इम् इति तद्भवति एवं च यत्र अल्विधौ यत्र स्थानिवद्भावस्य प्रवेशः नास्ति तत्र इदं सूत्रं चरितार्थं खलु अनेन सूत्रेण प्रत्ययलक्षणम् आश्रित्य इमादयः विधयः भवन्ति इति वक्तुं शक्यते खलु तत्तु झटिति उपतिष्ठति तत्तु झटिति उपतिष्ठति हल्याभ्य सूत्रं झटिति उपतिष्ठति तथा वक्तुं न शक्यते एवञ्च इदानीं तर्हि यत्र अल्विधौ स्थानिवद्भावस्य प्रवृत्तिः नास्ति तत्र अल्विधौ इदं सूत्रं चरितार्थम् अतः कथं ज्ञापकं भवितुं कथम् अस्य नियमत्वम् अत्रणेट् भवति अत्रणेट् ह अस्ति अन्तिमे किं भवति टकारः कथम् आगच्छति भवान् वदतु अत्रणेट् इति रूपं साधनीयम् इदानीम् अस्माकं कृते अतृणः जातं तृणः इम् इति भवति ए भवति भवतु अतृणेः जातं ट कथम् आगच्छति ओड इत्यनेन ततः परं अवगतम् अत्रणेट् इदानीं तर्हि यत्र अल्विधौ स्थानिवद्भावः न भवति तत्र इदं सूत्रं चरितार्थम् इति कृत्वा नियमाय इदं सूत्रं भवितुं नार्हति इति केचन वदेयुः तस्य उत्तरं ददाति कः शब्दरत्नकारः वस्तुतः नियमार्थम् इति समर्थयितुम् आदौ एवं प्रश्नं कृत्वा तस्य समाधानं केवलं समाधानं ददाति प्रश्नस्तु इत्थं केवलं समाधानमेव अत्र लिखति एवं च अल्विधौ यत्र स्थानिवद्भावेन प्रवृत्तिः स्थानिवद्भावस्य प्रवृत्तिः नास्ति तत्र अनेन सूत्रेण प्रत्ययलक्षणेन कार्यं कर्तुम् इदं सूत्रम् अपेक्षते अतः न भवति खलु इति चेत् तर्हि अस्तु तर्हि तृणः इम् इत्यत्र हल् इत्यस्य अनुवृत्तिं न स्वीकुर्मः मास्तु हल् इत्यस्य अनुवृत्तिः मास्तु तर्हि कः अर्थः स्यात् बन्धनः कः अर्थः स्यात् पिति परे सा हल् वा भवतु अच् वा भवतु एवं च अचि अपि स्यात् तर्हि यदि अच् वर्णोऽपि पित् भवति कुत्र भवति इति अहम् उदाहरणं प्रदर्शयामि इदानीं तेनैव प्रदर्श्यते तर्हि इदानीं यदि हलः अनुवृत्तिः सूत्रे नास्ति तृणः इम् इत्यत्र हलः अनुवृत्तिः नास्ति तदानीं किं स्यात् लोट् लकारेपि भवति सः वदति स्वयं वदति तस्य समाधानमपि सः वदति इदानीं तर्हि किं जातम् इदानीं यदि हलः अनुवृत्तिः नास्ति तर्हि अच्परकपित्वम् अस्ति चेदपि इमागमः स्यात् खलु एवं सति तृणहानि कुत्र रूपं भवति नी श्रूयते मेर्नि नीते मेर्नि लोट एवञ्च तृणहानि इत्यादिषु नीत्यस्य आडुत्तमस्य पिच्च इत्यनेन आडागमः भवति सः पिदपि भवति पिच्च इत्यादि इदानीं सः पित् अस्ति वा न वा अजादि अपि अस्ति तृण इति अस्ति इदानीं श्रम आदेशपुरस्सरं तृण अस्ति श्रमः धातुः अस्ति तृणः इति तदानीम् अत्रापि किं स्यात् तृणः इति इमागमः स्यात् यदि हलः अनुवृत्तिः नास्ति तर्हि सामान्यतया अझल् सर्वत्रापि यत्रापि पित्वं दृश्यते तत्रापि इमागमः स्यात् तदानीं तृणहानि इत्यत्रापि इमागमस्य प्रसक्तिः अतः किमुच्यते इदानीं समाधानम् एतावत्पर्यन्तं प्रश्नः एव आसीत् इदानीं समाधानं भवति तृणः इति सूत्रे अचि न इति अनुवृत्त्या
तृणः इम् इत्यत्र हलः अनुवृत्ति मास्तु किं कुर्मः अचि न इत्यस्य अनुवृत्ति एवं च कथं नियमं प्रकल्पयामः इमागमः अचि न भवति इमागमः अचि न भवति अतः तृणः इत्यत्र निवृत्तं कथं नाम अचि न इति अनुवृत्तं पूर्वसूत्र अनुवृत्तिः खलु वदते पूर्वस्मात् सूत्रात् आगच्छति ततः पूर्वं किं सूत्रमिति पश्यतु एवं च अचि न इति अनुवृत्ते अचि न भवति इति यदा निषेधः हलि भवति इति न वदति सः इदानीम् अचि न भवति तावत् मात्रं विदधः तदानीम् इदानीम् अल्विधिः अस्ति वा अचि न भवति तावदेव वदति तावता अर्थः कथं सम्पद्यते हलि भवति इत्यर्थः हलादौ इति भवति इत्यर्थः परन्तु हल् ग्रहणं तु नास्ति तेन अयम् अल्विधिः इति वक्तुं न शक्यते अचि न भवति इत्येतावन्मात्रं विदधः एवं च अल्विधिः नास्ति इति कृत्वा तत्रापि स्थानिवद्भावेनैव कार्यं इत्युक्ते अस्य नियमत्वं प्रकल्पनीयं खलु सूत्रस्यास्य नियमत्वं प्रकल्पनीयं नियमत्वं कथं प्रकल्प्यते यदा तेन सूत्रेण सिद्धे अतः प्रतीकमादाय सिद्धे इति प्रतीकमादाय अयम् उपक्रमः अतः कथं सिद्ध्यति इति ते क्रमशः वदन्ति अत्रापि प्रत्ययलक्षणस्य अल्विधौ अपि प्रत्ययलक्षणस्य आवश्यकता नास्ति अत्रापि स्थानिवदादेशो इत्यनेनैव निर्वाहः इत्यनुवृत्त्या तृणहानि इत्यादौ व्यावृत्तौ हलि इति अननुवृत्त्या हल् इत्यस्य अनुवृत्तिः नास्ति अननुवृत्त्या अतृणेन् इत्यस्य सिद्धिः अतः अत्र हल् ग्रहणाभावेपि अचि न इति कथनेन अयं न अल्विधिः इति कृत्वा तेनैव निर्वाहः स्थानिवत्सूत्रेणैव निर्वाहः अतः इदम् अस्य सूत्रस्य अपेक्षा नासीत् तथापि सूत्रम् आरब्धं तत् सूत्रं किं करोति नियमं प्रकल्पयति तथैव अपरमपि उदाहरणं शास इदं हलो मित्राशिव मित्रशिः मित्रं शास्ति इति मित्रशीः अत्रापि पश्यन्तु शास् धातुः अस्ति अत्रापि अस्ति शास् धातु शास् धातु परं क्विप् प्रत्ययः शास् धातु मित्रं शास्ति इति अत्र क्विप् प्रत्ययः क्विप् सर्वापः एवं इदानीं क्विपः शास इदं हलोः इति सूत्रेण शास् सम्बन्धी यः आकारः तस्य इकारः विधीयते कदा विधीयते अर्थः कथमस्ति एकवारम् अर्थं चिन्तयन्ति चेत् तत्र अर्थवत् सूत्रस्य प्रवृत्तिः अस्ति वा प्रत्ययलक्षणस्य प्रवृत्तिः एकवारम् अर्थं वदन्तु शास इदं हलोः अंगी हला तत्रापि हल् इत्यस्यैव अपेक्षा वर्तते हलादौ खलु अतः हलादित्वमस्ति इति कृत्वा हल् अल्विधिः अस्ति इति कृत्वा क्विपम् आनेतुं न शक्नुमः खलु स्थानिवदादेशो अनल्विधो क्विपम् आनेतुं न शक्नुमः अल्विधिः अस्ति इति कृत्वा तदानीम् इत्थं न स्यात् शास्त्रम् उपधायाः यः आकारस्य इकारः न स्यात् अतः अत्र प्रत्ययलक्षणेन क्विपम् आनीय साधयामः अतः अत्र इदं सूत्रं चरितार्थं प्रत्ययलक्षणं सूत्रं चरितार्थं खलु इति चेत् नास्ति अत्रापि आगच्छति कथम् आगच्छति अचिन इति न अचिन शास इदं हलो इत्यत्र हल् इति ग्रहणं न कुर्मः तदानीं सूत्रस्य स्वरूपं वद शास इत् अङि शास इत् अङि यदि अजादौ शासः उपधायाः इकारादेशस्य तर्हि अङि एव इति नियमः हल् नास्ति इदानीं सूत्रे तर्हि कथं नियमं प्रकल्पयति शासः अजादौ यदि इकारादेशः चेत् तर्हि अङादौ एव अङि एव भवति अर्थात्
अजादौ अङि इति नियमः कृतः। एवं सति किं जातं, हलि भवति इति तु न वक्तव्यस्य आवश्यकता नागच्छति इदानीं। नागच्छति चेत् इदानीम् अयम् अल्विधिः इति वक्तुं न शक्यते। एवं स्थानिवद्भावेनैव क्विप् आगच्छति, हल् अस्ति इति कृत्वा खलु तत्र अयम् अल्विधिः अत्र स्थानिवद्भावः न प्रवर्तते इति वक्तुम्। इदानीं हल् एव निवृत्तः तस्मात् सूत्रात्। तर्हि शास इत् अङि इति सूत्रस्वरूपं जातम्। एवं च सूत्रार्थः कथं जातः, शासः यदि इकारागमः उपधायाः इकारः तर्हि अजादौ अङि एव। हलि इत्यस्य तु प्रवृत्तिः अत्र नास्ति, अतः स्थानिवद्भावस्य निषेधः भवति इति वक्तुं न शक्यते। यदि न शक्यते तर्हि स्थानिवद्भावेनैव क्विप् आगच्छति। एवं च मित्रशिः इत्यत्र आकारस्य स्थाने इकारः भवति, वृत्तविसर्गे मित्रशिः इति रूपमपि सिद्ध्यति। अङ् प्रत्ययः नास्ति, तावन्मात्र हलादौ इति न उक्तम्। अजादौ भवति चेत् अङि एव, हलादौ स्यादेव, अर्थः आगच्छति खलु। नियमः कुत्र कृतः, अजादिविषये कृतः। अजादौ भवति चेत् अङि एव, हलादौ कुत्र इति न उक्तम्, अर्थात् सर्वत्र हलादौ भवति। एवम् एवम् अवगच्छति वा न अवगतम्? किं किम् इदानीं सूत्रे शासयितं हलोः इति सूत्रम् आसीत्। तदानीं कः अर्थः आसीत्, अङि हलादौ च। इदानीं हल् पदं मास्तु, हल् पदं मास्तु चेत् किं स्यात्, अर्थः कथं स्यात्, शास उपधाया इकारस्य अजादौ अङि। इदानीं तावन्मात्र अजादि विषये नियमः कृतः। अजादौ यदि भवति अङ्ग्रहण सामर्थ्यादेव, अङ् विशेषेण स्वीकृतं सूत्रे अजादि एवं। तर्हि हलादि विषये नियमः किं, यः कोऽपि हल् भवति चेदपि भवति इत्यर्थः आगतः। एवं च हल् ग्रहणाभावेपि हलादौ प्रवर्तते, अतः तत्र अल्विधिः नास्ति इति कृत्वा स्थानिवद्भावेनैव क्विपम् आनेतुं शक्नुमः। एवं च तत्रापि स्थानिवत्सूत्रेणैव निर्वाहः भवति, तदर्थमपि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य आवश्यकता नास्ति। एवं च सर्वत्रापि यत्र यत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रवर्तनीयं, तत्र सर्वत्रापि स्थानिवदादेशेनैव कार्ये सिद्धे निर्वाहे जाते पुनः इदं सूत्रम् आरब्धम्। इदं सूत्रं नियमार्थं भवति, तन्नियमस्वरूपं पूर्वम्। नियमस्य प्रतिपादनाय अयमुपक्रमः शब्दरत्नकारः। यदि कथञ्चित् तस्य अन्यत्र चारितार्थं चेत् तत् नियमं प्रकल्पयितुं न शक्नुयात्। अतः एतादृशस्थलेषु अपि स्थानिवत्सूत्रेणैव निर्वाहः भवति, अतः इदं सूत्रं नापेक्षते स्म, तथापि सूत्रम् आरब्धं सत् किं ज्ञापयति, एतादृशं नियमं ज्ञापयति। अवगतम्? तदेव नियमस्वरूपं। मूले उक्तं खलु नियमस्वरूपं, यत्र प्रत्ययस्य असाधारणं शासः उपधायाः आकारस्य एकारश्चेत् अजादौ अङि एव। अजादौ किङिति चेत् अङि एव, तदेव नियमस्वरूपं तत्रैव लिखितम्। अजादौ किङिति चेत् अङि एव इति नियमेन अजादिव्यावृत्तौ तत्र हल् ग्रहण अकरणेन, हल् ग्रहण अभावेपि अकरणेन मित्रशिः इत्यस्य सिद्धिः। एवम् अन्यत्रापि इति भावः। एवम् अन्यत्र यत्र यत्र प्रत्ययलक्षणं इष्यते तत्र सर्वत्रापि इत्थं व्यवस्था स्थानिवत् सूत्रेणैव व्यवस्था क्रियते। एवं च तेनैव सिद्धे इदं सूत्रम् आरब्धं सत् नियमयति, यत्र प्रत्ययस्य असाधारणं स्वरूपं कार्यस्य प्रयोजकं असाधारणं रूपं प्रयोजकम् इति तत्तादृशस्थले
प्रत्ययलक्षणं भवति इति। यथा सुदृशप्रसादः इत्यत्र असन्तः इति तत् न केवलम् असाधारणधर्मः प्रत्ययस्य नास्ति इति उक्त्वा तत्र प्रत्ययलक्षणं न भवति। अवगतम्? आङीति तदा अत्र स्वयमेव कल्पयति। कुत्र? सूत्रे अस्ति एव खलु, शास इदं खलु, अङ् अस्ति खलु, सूत्रे एव अस्ति, कल्पयति किमर्थम्? अस्तु, एतावत् भवतु, पुनः अग्रे पश्यामः।